इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः परमानन्द झा। प्रथमं मुख्य वार्ताः। प्रशासनेन कोविड रोगिणां कृते 17 महत्वाधायी चिकित्सोपकरणानां आयातार्थं अनुमतिः प्रदत्ता। कोविड मसूरणाभियानस्य तृतीये चरणे कोविन पोर्टल माध्यमेन विगते दिवसद्वये 12,00,000+2 कोटि संख्यकैः जनैः पंजीकरणं विहितम्। भारत बायोटेक इति समवायेन राज्य प्रशासनेभ्यः कोवैक्सीन इति कोविड मसूरणस्य मूल्यं 600 न्यूनीकृत्य सम्प्रति 400 विहितम्। उत्तराखण्डे कोविड संक्रमण प्रकरणेषु आत्यन्तिक वृद्धिम् अभिलक्ष्य तत्रत्य प्रशासनेन तीर्थयात्रिणां कृते वार्षिकी चतुर्धाम यात्रा निरस्ता। अपि च पश्चिम बंगाले विधानसभा निर्वाचनानां अष्टमे अन्तिमे च चरणे मतदानानि गतदिवसे शान्तिपुरस्सरं सम्पन्नानि। प्रिय श्रोतारः, समस्तेपि देशे पुनः प्रवर्धमानेन कोरोना संक्रमणेन जनाः नितरां भयाकुलाः दृश्यन्ते। भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणम् अवश्यं स्वीकुर्युः, असावधानतां नैव कुर्युः, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्युः। मुखावरणं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। प्रशासनेन कोविड रोगिणां कृते 17 महत्वाधायी चिकित्सोपकरणानां आयातार्थं अनुमतिः प्रदत्तास्ति। नूतन प्रावधानस्य अन्तर्गतं सीमाशुल्क विभागतः त्वरितानुमतेः अनन्तरं आयातकैः अनिवार्यतया घोषणापत्रं प्रदातव्यं भविष्यति। एवं सति दीर्घ प्रक्रिया कारणात् आवश्यक चिकित्सोपकरणानां आपूर्तौ विलम्बः वारितो भविष्यति। उपभोक्तृ कार्य विभागेन सन्दर्भेऽस्मिन् सद्यः आदेशः प्रसारितः। आदेशोऽयम् आगामि मासत्रयं यावत् प्रभावी स्थास्यति। अत्रान्तरे प्रधानमन्त्री श्रीनरेन्द्र मोदी सेनाध्यक्षेण एमएम नरवणे इत्यनेन साकं गतदिवसे कोविड महामारीं विरुध्य संघर्षाय सेनायाः प्राक्सज्जाः पदक्षेपांश्च सविस्तरं समीक्षितवान्। श्रीमोदी अद्य पूर्वाह्णे सपाद 11 वादने कोविड विषये मन्त्रिमण्डलीय उपवेशनस्य अध्यक्षतां निर्वक्ष्यति। कोविड मसूरणाभियानस्य तृतीये चरणे कोविन पोर्टल माध्यमेन विगते दिवसद्वये 12,00,000+2 कोटि संख्यकैः जनैः पंजीकरणं विहितम्। केन्द्रीय स्वास्थ्य मन्त्रालयः जनान् आह्वयत् यत् 18 अधिकवयोवर्गीयाः जनाः www.cowin.gov.in इति आन्तर्जालिक पटले अवश्यमेव स्वीयं पंजीकरणं विदध्युः। एषां कोविड मसूरणाभियानं श्वः अर्थात् मे मासस्य प्रथम दिनांकात् प्रारब्धं भविष्यति। भारत बायोटेक इति समवायेन राज्य प्रशासनेभ्यः कोवैक्सीन इति कोविड मसूरणस्य मूल्यं 600 न्यूनीकृत्य सम्प्रति 400 विहितम्। एष समवायः स्पष्टीकृतवान् यत् तेन एष निर्णयः सार्वजनिक स्वास्थ्य व्यवस्थायाः समक्षम् अनेकानि समाह्वानानि अभिलक्ष्य गृहीतः। उत्तराखण्डे कोविड संक्रमण प्रकरणेषु आत्यन्तिक वृद्धिम् अभिलक्ष्य तत्रत्य प्रशासनेन तीर्थयात्रिणां कृते वार्षिकी चतुर्धाम यात्रा निरस्ता। राज्य मुख्यमंत्री श्री तीरथ सिंह रावतः गतदिवसे देहरादूने वार्ताहरान् व्याहरत् यत् गंगोत्री यमुनोत्री केदारनाथ बद्रीनाथाख्यानां चतुर्धामनां कृते आन्तर्जालिक पटलानि निर्धारित कार्यक्रमानुसारं अग्रिमे मासे उद्घाटितानि भविष्यन्ति। पश्चिम बंगाले विधानसभा निर्वाचनानां अष्टमे अन्तिमे च चरणे मतदानानि गतदिवसे शान्तिपुरस्सरं सम्पन्नानि। सम्प्रति परश्वः सकलैरपि 5 राज्यैः सम्बद्धायाः मतगणनायाः प्रतीक्षा विधीयते। इति वार्ताः।